श्रीनारायण स्तोत्रम्। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिभिर्ध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं यं ब्रह्मा वरुणेन्द्ररुद्रमरुतः स्तुवन्ति दिव्यैस्तवैः वेदैः साङ्गपदक्रमोपनिषदैर्गायन्ति यं सामगाः ध्यानावस्थिततद्गतेन मनसा पश्यन्ति यं योगिनो यस्यान्तं न विदुः सुरासुरगणा देवाय तस्मै नमः। हे राम पुरुषोत्तम नरहरे नारायण केशव गोविंद गरुड़ध्वज गुणनिधे दामोदर माधव। हे कृष्ण कमलापते यदुपते सीतापते श्रीपते वैकुंठाधिपते चराचरपते लक्ष्मीपते पाहि माम्। आदौ राम तपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेही हरणं जटायुमरणं सुग्रीव सम्भाषणं बाली निर्दलनं समुद्रतरणं लङ्कापुरी दाहनं पश्चाद्रावण कुम्भकर्णहननं एतद्धि रामायणम्। आदौ देवकी गर्भजननं गोपीगृहे वर्धनं मायापूतन जीवितापहरणं गोवर्धनोद्धारणं कंसोच्छेदन कौरवादिहननं कुन्तीसुतापालनम्। एतत् श्रीमद्भागवत पुराण कथितं श्रीकृष्णलीलामृतम्। कस्तूरी तिलकं ललाटपटले वक्षःस्थले कौस्तुभं नासाग्रे वरमौक्तिकं करतले वेणुः करे कङ्कणं सर्वाङ्गे हरिचन्दनं सुललितं कण्ठे च मुक्तावलिः गोपश्रीपरिवेष्टितो विजयते गोपालचूडामणिः। फुल्लेन्दीवरकान्तिमिन्दुवदनं वरहावतं सप्रियं श्रीवत्साङ्कमुदारकौस्तुभधरं पीताम्बरं सुन्दरं गोपीनां नयनोत्पलार्चिततनुं गोगोपसङ्घावृतं गोविन्दं कणवेणुनादनपरं दिव्याङ्गभूषां भजे। शशङ्खचक्रं सकरीटकुण्डलं सपेतवस्त्रं सरसेरुहेक्षणं सहारवक्षस्थलकौस्तुभं श्रियं नमामि विष्णुं शिरसा चतुर्भुजं। त्वमेव माता च पिता त्वमेव बन्धुश्च सखा त्वमेव विद्या द्रविणं त्वमेव सर्वं मम देवदेव। राम रामेति रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने। श्री गोपाल स्तोत्रम्। येन मीन स्वरूपेण वेदा संरक्षिता पुरा सैव वेद संहर्ता गोपालः शरणं मम। पृष्ठे यः कूर्मरूपेण दधार धरणीतलं स एव सृष्टिसंहर्ता गोपालः शरणं मम। वाराहरूपा सम्भूत्या दंष्ट्राग्रेयो महीं दधौ स भूमिभारहरणो गोपालः शरणं मम। जग्राहयो नृसिंहस्य रूपं प्रह्लादहेतवे स योद्धुमुद्यतः सम्यक् गोपालः शरणं मम। येन वामनरूपेण वञ्चितो बलिभूमिपः स एव गोपनारीभिर्गोपालः शरणं मम।
येनेयं जामदग्ने येन पृथिवी निःसत्रिया कृता स एव सत्रियहितो गोपालः शरणं मम। दशास्यो दाशरथिना येन रामेण मारितः स पञ्चाश प्राप्तबलो गोपालः शरणं मम। कालन्दे कर्षितायेन रामरूपेण कौतुकात् तज्जलक्रीडनासक्तो गोपालः शरणं मम। येन बौद्धस्वरूपेण लोका पाखण्डमार्गगाः स एव पाखण्डहरो गोपालः शरणं मम। गमिष्यन्ति संयम्येन राक्षसाः कल्किरूपिणा संरक्षतां गतिर्दाता गोपालः शरणं मम। गोवर्धनो गिरिर्येन स्थापितः कञ्जवत्करे उलूखक्लेन सहितो गोपालः शरणं मम। एकादश स्वीयधाम्ना मावलिम्योल्लिखित हृदि कृष्णप्रसादयुक्तस्य स्वयाति परमां गतिम्। श्रीगोस्तोत्रम्। अवतारो गवां श्रेष्ठः सर्वेषु भुवि जन्तुषु यतस्तासां विकारोऽपि उपकाराय जायते। गच्छन्त्यः संस्थिता सुप्ता सकृन्मूत्रकृतोऽपि वा गावः पुनन्ति लोकास्त्रे न तो देवत्वमागता। शुभ्रा पीतास्तथा श्यामाश्चित्रा विलोहितास्तथा कुर्वतीन्द्रहृदि स्थानं गावः प्रकृतिशोभना। लोके मृतं यथा क्षीरं गोमयं पावनं परम् आयुर्धृतं तथा चैव मूत्रं रोगविनाशनम् अपूर्वं पञ्चगव्यं च तीर्थं कल्मषनाशनम्। एषा परम्परा भव्या दुर्लभासुरभिं विना प्रत्यक्षदेवता गावो वै लोकमातरः। तस्मादर्चतमायेता रक्षणीया प्रयत्नतः। गोदानं च परं दानं गोधनं च परं धनं। गोभक्तिः परमा सिद्धिर्गोसेवा परमा गतिः। गावो यत्र हि पूज्यन्ते पालयन्ते चैव यत्नतः। गोपालो भगवास्तत्र मुदा वसति नित्यशः। गावो मे पुरतः सन्तु गावो मे सन्तु पृष्ठतः। गावो मे सर्वतः सन्तु गवां मध्ये वसाम्यहम्। गां विना न हि मे शान्तिर्भवेद्यः परत्र च इति संचिन्त्य भगवान् गोलोकमधितिष्ठति। अस्ति गोसदृशं नैव त्रिषु लोकेषु किञ्चन। यद्वशे भगवान् विष्णुः पश्चाद्धावति नित्यशः। गोमातस्त्वं न हि धन्यासि धन्यं च तव जीवनं। धन्याश्च ते नरालोके त्वत्सेवाव्रतिनश्च ये। श्रीलक्ष्मीनारायण स्तोत्रम्। आर्तानां दुःखशमने दीक्षितां प्रभुमव्ययम् अशेष जगदाधारं लक्ष्मीनारायणं भजे। अपार करुणाम्बोधिम् आपद्बान्धवमच्युतम् अशेष दुःखशान्त्यर्थं लक्ष्मीनारायणं भजे। भक्तानां वत्सलं भक्ति गम्यं सर्वगुणाकरम् अशेष दुःखशान्त्यर्थं लक्ष्मीनारायणं भजे। सुहृदं सर्वभूतानां सर्वलक्षणसंयुतम् अशेष दुःखशान्त्यर्थं लक्ष्मीनारायणं भजे। चिदचित् सर्वजन्तूनाम् आधारं वरदं परम्
अशेष दुख शांत्यर्थम लक्ष्मी नारायणं भजे। शंख चक्रधरं देवं लोकनाथं दयानिधिं अशेष दुख शांत्यर्थम लक्ष्मी नारायणं भजे। पीतांबरधरं विष्णुं बिलसत् सूत्रशोभितम् अशेष दुख शांत्यर्थम लक्ष्मी नारायणं भजे। हस्तेन दक्षिणेन यजम् अभयप्रदमक्षरम् अशेष दुख शांत्यर्थम लक्ष्मी नारायणं भजे। यः पठेत् प्रातरुत्थाय लक्ष्मी नारायणाष्टकम् विमुक्तः सर्वपापेभ्यः विष्णुलोकं सगत्। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिभिर्ध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं। यं ब्रह्मा वरुणेन्द्ररुद्रमरुतः स्तुवन्ति दिव्यैस्तवैः वेदैः शाङ्खपदक्रमोपनिषदैर्गायन्ति यं सामगा। ध्यानावस्थिततद्गतेन मनसा पश्यन्ति यं योगिनो यस्यान्तं न विदुः सुरासुरगणा देवाय तस्मै नमः। हे राम पुरुषोत्तम नरहरे नारायण केशव गोविंद गरुड़ध्वज गुणनिधे दामोदर माधव। हे कृष्ण कमलापते यदुपते सीतापते श्रीपते वैकुंठाधिपते चराचरपते लक्ष्मीपते पाहि माम्। आदौ राम तपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेही हरणं जटायुमरणं सुग्रीव संभाषणं बाली निर्दलनं समुद्रतरणं लंकापुरी दाहनं पश्चाद्रावण कुंभकर्णहननं एतद्धि रामायणम्। आदौ देवकी गर्भजननं गोपीगृहे वर्धनं मायापूतन जीवितापहरणं गोवर्धनोद्धारणं कंसोच्छेदन कौरवादिहननं कुन्तीसुतापालनम्। एतत् श्रीमद्भागवत पुराण कथितं श्रीकृष्णलीलामृतम्। कस्तूरीतिलकं ललाटपटले वक्षःस्थले कौस्तुभं नासाग्रे वरमौक्तिकं करतले वेणुः करे कङ्कणं सर्वाङ्गे हरिचन्दनं सुललितं कंठे च मुक्तावलिः गोपश्रीपरिवेष्टितो विजयते गोपालचूडामणिः। फुल्लेन्दीवरकान्तिमिन्दुवदनं वरहावतंसप्रियं श्रीवत्साङ्कमुदारकौस्तुभधरं पीताम्बरं सुन्दरं गोपीनां नयनोत्पलार्चिततनुं गोगोपसङ्घावृतं गोविन्दं कणवेणुनादनपरं दिव्याङ्गभूषां भजे। शशंखचक्रं सकरीटकुण्डलं सपेतवस्त्रं सरसेरुहेक्षणं सहारवक्षस्थलकौस्तुभं श्रियं नमामि विष्णुं शिरसा चतुर्भुजं। त्वमेव माता च पिता त्वमेव बन्धुश्च सखा त्वमेव विद्या द्रविणं त्वमेव सर्वं मम देवदेव। राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने। श्री गोपाल स्तोत्रम्। येन मीन स्वरूपेण वेदा संरक्षिता पुरा सैव वेद संहर्ता गोपालः शरणं मम।
पृष्ठे यः कूर्मरूपेण दधार धरणीतलं स एव सृष्टिसंहर्ता गोपालः शरणं मम। वाराहरूपा सम्भूत्या दंष्ट्राग्रेयो महिं दधौ स भूमिभारहरणो गोपालः शरणं मम। जग्राहयो नृसिंहस्य रूपं प्रह्लादहेतवे स योद्धुमुद्यतः सम्यक् गोपालः शरणं मम। येन वामनरूपेण वञ्चितो बलिभूमिपः स एव गोपनारीभिर्गोपालः शरणं मम। येनेयं जामदग्नेयेन पृथिवी निःक्षत्रिया कृता स एव क्षत्रियहितो गोपालः शरणं मम। दशास्यो दाशरथिना येन रामेण मारितः स पञ्चाश प्राप्तबलो गोपालः शरणं मम। कालन्दीकर्षिता येन रामरूपेण कौतुकात् तज्जलक्रीडनासक्तो गोपालः शरणं मम। येन बौद्धस्वरूपेण लोका पाखण्डमार्गगाः स एव पाखण्डहरो गोपालः शरणं मम। गमिष्यन्ति स्वयं येन राक्षसाः कल्किरूपिणा स रक्षतां गतिर्दाता गोपालः शरणं मम। गोवर्धनो गिरिर्येन स्थापितः कञ्जवत्करे उलूखक्लेन सहितो गोपालः शरणं मम। एकादश स्वीयधाम्ना मावलिं यो लिखेत् हृदि कृष्णप्रसादयुक्तस्य स याति परमां गतिम्। श्रीगोस्तोत्रम्। अवतारो गवां श्रेष्ठः सर्वेषु भुवि जन्तुषु यतस्तासां विकारोऽपि ह्युपकाराय जायते। गच्छन्त्यः संस्थिता सुप्ता सकृन्मूत्रकृतोऽपि वा गावः पुनन्ति लोकास्त्रे न तो देवत्वमागता। शुभ्रा पीतास्तथा श्यामाश्चित्रा विलोहितास्तथा कुर्वते नृहृदि स्थानं गावः प्रकृतिशोभना। लोके मृतं यथा क्षीरं गोमयं पावनं परम् आयुर्धृतं तथा चैव मूत्रं रोगविनाशनम् अपूर्वं पञ्चगव्यं च तीर्थं कल्मषनाशनम्। एषा परम्परा भव्या दुर्लभासुरभिं विना प्रत्यक्षदेवता गावो वै लोकमातरः तस्मादर्चतमायेता रक्षणीया प्रयत्नतः। गोदानं च परं दानं गोधनं च परं धनं गोभक्तिः परमा सिद्धिर्गोसेवा परमा गतिः। गावो यत्र हि पूज्यन्ते पालयन्ते चैव यत्नतः गोपालो भगवास्तत्र मुदा वसति नित्यशः। गावो मे पुरतः सन्तु गावो मे सन्तु पृष्ठतः गावो मे सर्वतः सन्तु गवां मध्ये वसाम्यहम्। गां विना नहि मे शान्तिर्भवेद्यः परत्र च इति संचिन्त्य भगवान् गोलोकमधितिष्ठति। अस्ति गोसदृशं नैव त्रिषु लोकेषु किञ्चन यद्वशी भगवान् विष्णुः पश्चाद्धावति नित्यशः। गोमातस्त्वं नहि धन्यासि धन्यं च तव जीवनं धन्याश्च ते नरालोके त्वत्सेवाव्रतिनश्च ये। श्रीलक्ष्मी नारायण स्तोत्रम्। आर्तानां दुःखशमने दीक्षितां प्रभुमव्ययम् अशेष जगदाधारं
लक्ष्मीनारायणं भजे अपार करुणाम्बोधिम् आपद्बान्धवमच्युतम् अशेष दुःखशान्त्यर्थं लक्ष्मीनारायणं भजे भक्तानां वत्सलं भक्ति गम्यं सर्वगुणाकरम् अशेष दुःखशान्त्यर्थं लक्ष्मीनारायणं भजे सुहृदं सर्वभूतानां सर्वलक्षणसंयुतम् अशेष दुःखशान्त्यर्थं लक्ष्मीनारायणं भजे चिदचित् सर्वजन्तूनां आधारं वरदं परम् अशेष दुःखशान्त्यर्थं लक्ष्मीनारायणं भजे शङ्खचक्रधरं देवं लोकनाथं दयानिधिम् अशेष दुःखशान्त्यर्थं लक्ष्मीनारायणं भजे पीताम्बरधरं विष्णुं विलसत्सूत्रशोभितम् अशेष दुःखशान्त्यर्थं लक्ष्मीनारायणं भजे हस्तेन दक्षिणेन यजम् अभयप्रदमक्षरम् अशेष दुःखशान्त्यर्थं लक्ष्मीनारायणं भजे यः पठेत् प्रातरुत्थाय लक्ष्मीनारायणाष्टकम् विमुक्तः सर्वपापेभ्यः विष्णुलोकं स गच्छति शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिभिर्ध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं यं ब्रह्मा वरुणेन्द्ररुद्रमरुतः स्तुवन्ति दिव्यैस्तवैः वेदैः शाङ्खपदक्रमोपनिषदैर्गायन्ति यं सामगा ध्यानावस्थिततद्गतेन मनसा पश्यन्ति यं योगिनो यस्यान्तं न विदुः सुरासुरगणा देवाय तस्मै नमः हे राम पुरुषोत्तम नरहरे नारायण केशव गोविंद गरुड़ध्वज गुणनिधे दामोदर माधव हे कृष्ण कमलापते यदुपते सीतापते श्रीपते वैकुंठाधिपते चराचरपते लक्ष्मीपते पाहि माम् आदौ राम तपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेही हरणं जटायुमरणं सुग्रीव संभाषणं बाली निर्दलनं समुद्रतरणं लंकापुरी दाहनं पश्चाद्रावण कुंभकर्णहननं एतद्धि रामायणम् आदौ देवकी गर्भजननं गोपीगृहे वर्धनं मायापूतन जीवितापहरणं गोवर्धनोद्धारणं कंसोच्छेदन कौरवादिहननं कुन्तीसुतापालनम् एतत् श्रीमद्भागवत पुराण कथितं श्रीकृष्णलीलामृतम् कस्तूरीतिलकं ललाटपटले वक्षःस्थले कौस्तुभं नासाग्रे वरमौक्तिकं करतले वेणुः करे कङ्कणं सर्वाङ्गे हरिचन्दनं सुललितं कंठे च मुक्तावलिः गोपश्रीपरिवेष्टितो विजयते गोपालचूडामणिः फुल्लेन्दीवरकान्तिमिन्दुवदनं वरहावतं सप्रियं श्रीवत्साङ्कमुदारकौस्तुभधरं पीताम्बरं सुन्दरं गोपीनां नयनोत्पलार्चिततनुं गोगोपसङ्घावृतं गोविन्दं कणवेणुनादनपरं दिव्याङ्गभूषां भजे शशङ्खचक्रं सकरीटकुण्डलं सपेतवस्त्रं सरसेरुहेक्षणं
सहारवक्षस्थलकौस्तुभं श्रियं नमामि विष्णुं शिरसा चतुर्भुजं त्वमेव माता च पिता त्वमेव बन्धुश्च सखा त्वमेव विद्या द्रविणं त्वमेव सर्वं मम देवदेव। राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने। श्री गोपाल स्तोत्रम्। येन मीन स्वरूपेण वेदा संरक्षिता पुरा स एव वेद संहर्ता गोपालः शरणं मम। पृष्ठे यः कूर्मरूपेण दधार धरणीतलं स एव सृष्टिसंहर्ता गोपालः शरणं मम। वाराहरूपा सम्भूत्या दंष्ट्राग्रेयो महिं दधौ स भूमिभारहरणो गोपालः शरणं मम। जग्राहयो नृसिंहस्य रूपं प्रह्लादहेतवे स योद्धुमुद्यतः सम्यक् गोपालः शरणं मम। येन वामनरूपेण वञ्चितो बलिभूमिपः स एव गोपनारीभिर्गोपालः शरणं मम। येनेयं जामदग्नेयेन पृथिवी निःक्षत्रिया कृता स एव क्षत्रियहितो गोपालः शरणं मम। दशास्यो दाशरथिना येन रामेण मारितः स पञ्चाश प्राप्तबलो गोपालः शरणं मम। कालन्दीकर्षिता येन रामरूपेण कौतुकात् तज्जलक्रीडनासक्तो गोपालः शरणं मम। येन बौद्धस्वरूपेण लोकापाखण्डमार्गगाः स एव पाखण्डहरो गोपालः शरणं मम। गमिष्यन्ति स्वयं येन राक्षसाः कल्किरूपिणा स रक्षतां गतिर्दाता गोपालः शरणं मम। गोवर्धनो गिरिर्येन स्थापितः कञ्जवत्करे उलूखक्लेन सहितो गोपालः शरणं मम। एकादश स्वीयधाम्ना मावलिं यो लिखेत् हृदि कृष्णप्रसादयुक्तस्य स याति परमां गतिम्। श्रीगोस्तोत्रम्। अवतारो गवां श्रेष्ठः सर्वेषु भुवि जन्तुषु यतस्तासां विकारोऽपि उपकाराय जायते। गच्छन्त्यः संस्थिता सुप्ता सकृन्मूत्रकृतोऽपि वा गावः पुनन्ति लोकास्त्रे न तो देवत्वमागता। शुभ्रा पीतास्तथा श्यामाश्चित्रा विलोहितास्तथा कुर्वते नृहृदि स्थानं गावः प्रकृतिशोभना। लोके मृतं यथा क्षीरं गोमयं पावनं परम् आयुर्धृतं तथा चैव मूत्रं रोगविनाशनम् अपूर्वं पञ्चगव्यं च तीर्थं कल्मषनाशनम्। एषा परम्परा भव्या दुर्लभासुरभिं विना प्रत्यक्षदेवता गावो वै लोकमातरः तस्मादर्चतमायेता रक्षणीया प्रयत्नतः। गोदानं च परं दानं गोधनं च परं धनं गोभक्तिः परमा सिद्धिर्गोसेवा परमा गतिः। गावो यत्र हि पूज्यन्ते पालयन्ते चैव यत्नतः गोपालो भगवास्तत्र मुदा वसति नित्यशः। गावो मे पुरतः सन्तु गावो मे सन्तु पृष्ठतः गावो मे सर्वतः सन्तु गवां मध्ये वसाम्यहम्।
गां विना नहि मे शान्तिर्भवेद्यः परत्र च इति संचिन्त्य भगवान् गोलोकमधितिष्ठति। अस्ति गोसदृशं नैव त्रिषु लोकेषु किञ्चन यद्वसे भगवान् विष्णुः पश्चाद्धावति नित्यशः। गोमातस्त्वं नहि धन्यासि धन्यं च तव जीवनं धन्याश्च ते नरालोके त्वत्सेवाव्रतिनस्य ये। श्रीलक्ष्मीनारायण स्तोत्रम्। आर्तानां दुःखशमने दीक्षितां प्रभुमव्ययम् अशेष जगदाधारं लक्ष्मीनारायणं भजे। अपार करुणाम्बोधिम् आपद्बान्धवमच्युतम् अशेष दुःखशान्त्यर्थं लक्ष्मीनारायणं भजे। भक्तानां वत्सलं भक्ति गम्यं सर्वगुणाकरम् अशेष दुःखशान्त्यर्थं लक्ष्मीनारायणं भजे। सुहृदं सर्वभूतानां सर्वलक्षणसंयुतम् अशेष दुःखशान्त्यर्थं लक्ष्मीनारायणं भजे। चिदचित् सर्वजन्तूनां आधारं वरदं परम् अशेष दुःखशान्त्यर्थं लक्ष्मीनारायणं भजे। शङ्खचक्रधरं देवं लोकनाथं दयानिधिम् अशेष दुःखशान्त्यर्थं लक्ष्मीनारायणं भजे। पीताम्बरधरं विष्णुं विलसत्सूत्रशोभितम् अशेष दुःखशान्त्यर्थं लक्ष्मीनारायणं भजे। हस्तेन दक्षिणेन यजम् अभयप्रदमक्षरम् अशेष दुःखशान्त्यर्थं लक्ष्मीनारायणं भजे। यः पठेत् प्रातरुत्थाय लक्ष्मीनारायणाष्टकं विमुक्तः सर्वपापेभ्यः विष्णुलोकं स गच्छति। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिभिर्ध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं। यं ब्रह्मा वरुणेन्द्ररुद्रमरुतः स्तुवन्ति दिव्यैस्तवैः वेदैः साङ्गपदक्रमोपनिषदैर्गायन्ति यं सामगा। ध्यानावस्थिततद्गतेन मनसा पश्यन्ति यं योगिनो यस्यान्तं न विदुः सुरासुरगणा देवाय तस्मै नमः। हे राम पुरुषोत्तम नरहरे नारायण केशव गोविंद गरुड़ध्वज गुणनिधे दामोदर माधव। हे कृष्ण कमलापते यदुपते सीतापते श्रीपते वैकुंठाधिपते चराचरपते लक्ष्मीपते पाहि माम्। आदौ राम तपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेही हरणं जटायुमरणं सुग्रीव संभाषणं बाली निर्दलनं समुद्रतरणं लंकापुरी दाहनं पश्चाद् कुंभकर्णहननम् एतद्धि रामायणम्। आदौ देवकी गर्भजननं गोपीगृहे वर्धनं मायापूतन जीवितापहरणं गोवर्धनोद्धारणं कंसोच्छेदन कौरवादिहननं कुन्तीसुतापालनम्। एतत् श्रीमद्भागवत पुराण कथितं श्रीकृष्णलीलामृतं कस्तूरीतिलकं ललाटपटले वक्षःस्थले कौस्तुभं नासाग्रे वरमौक्तिकं करतले
वेणुः करे कङ्कणम् सर्वाङ्गे हरिचन्दनं सुललितं कण्ठे च मुक्तावलिः गोपश्रीपरिवेष्टितो विजयते गोपालचूडामणिः फुल्लेन्दीवरकान्तिमिन्दुवदनं वरहावतं सप्रियं श्रीवत्साङ्कमुदारकौस्तुभधरं पीताम्बरं सुन्दरं गोपीनां नयनोत्पलार्चिततनुं गोगोपसङ्घावृतं गोविन्दं कणवेणुनादनपरं दिव्याङ्गभूषां भजे शशङ्खचक्रं सकरीटकुण्डलं सपेतवस्त्रं सरसेरुहेक्षणं सहारवक्षस्थलकौस्तुभं श्रियं नमामि विष्णुं शिरसा चतुर्भुजं त्वमेव माता च पिता त्वमेव बन्धुश्च सखा त्वमेव विद्या द्रविणं त्वमेव सर्वं मम देवदेव राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने। श्री गोपाल स्तोत्रम् येन मीनस्वरूपेण वेदा संरक्षिता पुरा स एव वेदसंहर्ता गोपालः शरणं मम पृष्ठे यः कूर्मरूपेण दधार धरणीतलं स एव सृष्टिसंहर्ता गोपालः शरणं मम वाराहरूपा सम्भूत्या दंष्ट्राग्रेयो महिं दधौ स भूमिभारहरणो गोपालः शरणं मम जग्राहयो नृसिंहस्य रूपं प्रह्लादहेतवे स योद्धुमुद्यतः सम्यक् गोपालः शरणं मम येन वामनरूपेण वञ्चितो बलिभूमिपः स एव गोपनारीभिर्गोपालः शरणं मम येनेयं जामदग्नेयेन पृथिवी निःक्षत्रिया कृता स एव क्षत्रियहितो गोपालः शरणं मम दशास्यो दाशरथिना येन रामेण मारितः स पञ्चाश प्राप्तबलो गोपालः शरणं मम कालन्दीकर्षिता येन रामरूपेण कौतुकात् तज्जलक्रीडनासक्तो गोपालः शरणं मम येन बौद्धस्वरूपेण लोका पाखण्डमार्गगाः स एव पाखण्डहरो गोपालः शरणं मम गमिष्यन्ति स्वयं येन राक्षसाः कल्किरूपिणा संरक्षतां गतिर्दाता गोपालः शरणं मम गोवर्धनो गिरिर्येन स्थापितः कञ्जवत्करे उलूखक्लेन सहितो गोपालः शरणं मम एकादश स्वीयधाम्ना मावलिं यो लिखेत् हृदि कृष्णप्रसादयुक्तस्य स्वयाति परमां गतिम्। श्रीगोस्तोत्रम् अवतारो गवां श्रेष्ठः सर्वेषु भुवि जन्तुषु यतस्तासां विकारोऽपि ह्युपकाराय जायते गच्छन्त्यः संस्थिता सुप्ता सकृन्मूत्रकृतोऽपि वा गावः पुनन्ति लोकास्त्रे न तो देवत्वमागता शुभ्रा पीतास्तथा श्यामाश्चित्रा विलोहितास्तथा कुर्वतीन्द्रहृदि स्थानं गावः प्रकृतिशोभना लोके मृतं यथा क्षीरं गोमयं पावनं परम् आयुर्धृतं तथा चैव मूत्रं रोगविनाशनम् अपूर्वं पञ्चगव्यं च तीर्थं कल्मषनाशनम् एषा परम्परा भव्या दुर्लभा सुरभिं विना
प्रत्यक्ष देवता गावो गावो वै लोकमातरः तस्मादर्चतमायेता रक्षणीया प्रयत्नतः गोदानं च परं दानं गोधनं च परं धनं गोभक्तिः परमा सिद्धिर् गोसेवा परमा गतिः गावो यत्र हि पूज्यन्ते पालयन्ते चैव यत्नतः गोपालो भगवास्तत्र मुदा वसति नित्यशः गावो मे पुरतः सन्तु गावो मे सन्तु पृष्ठतः गावो मे सर्वतः सन्तु गवां मध्ये वसाम्यहम् गां विना नहि मे शान्तिर्भवेद्यः परत्र च इति संचिन्त्य भगवान् गोलोकमधितिष्ठति अस्ति गोसदृशं नैव त्रिषु लोकेषु किञ्चन यद्वसे भगवान् विष्णुः पश्चाद्धावति नित्यशः गोमातस्त्वं नहि धन्यासि धन्यं च तव जीवनं धन्याश्च ते नरालोके त्वत्सेवाव्रतिनश्च ये। श्रीलक्ष्मी नारायण स्तोत्रम् आर्तानां दुःखशमने दीक्षितां प्रभुमव्ययम् अशेष जगदाधारं लक्ष्मी नारायणं भजे अपार करुणाम्बोधिं आपद्बान्धवमच्युतम् अशेष दुःख शान्त्यर्थं लक्ष्मी नारायणं भजे भक्तानां वत्सलं भक्ति गम्यं सर्वगुणाकरम् अशेष दुःख शान्त्यर्थं लक्ष्मी नारायणं भजे सुहृदं सर्वभूतानां सर्वलक्षणसंयुतम् अशेष दुःख शान्त्यर्थं लक्ष्मी नारायणं भजे चिदचित् सर्वजन्तूनाम् आधारं वरदं परम् अशेष दुःख शान्त्यर्थं लक्ष्मी नारायणं भजे शङ्खचक्रधरं देवं लोकनाथं दयानिधिम् अशेष दुःख शान्त्यर्थं लक्ष्मी नारायणं भजे पीताम्बरधरं विष्णुं विलसत्सूत्रशोभितम् अशेष दुःख शान्त्यर्थं लक्ष्मी नारायणं भजे हस्तेन दक्षिणेन यजम् अभयप्रदमक्षरम् अशेष दुःख शान्त्यर्थं लक्ष्मी नारायणं भजे यः पठेत् प्रातरुत्थाय लक्ष्मी नारायणाष्टकम् विमुक्तः सर्वपापेभ्यः विष्णुलोकं स गच्छति शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिभिर्ध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं यं ब्रह्मा वरुणेन्द्ररुद्रमरुतः स्तुवन्ति दिव्यैस्तवैः वेदैः साङ्गपदक्रमोपनिषदैर्गायन्ति यं सामगा ध्यानावस्थिततद्गतेन मनसा पश्यन्ति यं योगिनो यस्यान्तं न विदुः सुरासुरगणा देवाय तस्मै नमः। हे राम पुरुषोत्तम नरहरे नारायण केशव गोविंद गरुड़ध्वज गुणनिधे दामोदर माधव हे कृष्ण कमलापते यदुपते सीतापते श्रीपते वैकुंठाधिपते चराचरपते लक्ष्मीपते पाहि माम् आदौ राम तपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेही हरणं जटायुमरणं सुग्रीव संभाषणं
बाली निर्दलनं समुद्रतरणं लङ्कापुरी दाहनं पश्चाद्रावणकुम्भकर्णहननम् एतद्धि रामायणम् आदौ देवकी गर्भजननं गोपीगृहे वर्धनं मायापूतनजीवितापहरणं गोवर्धनोद्धारणं कंसोच्छेदनकौरवादिहननं कुन्तीसुतापालनम् एतत् श्रीमद्भागवतपुराणकथितं श्रीकृष्णलीलामृतम् कस्तूरीतिलकं ललाटपटले वक्षःस्थले कौस्तुभं नासाग्रे वरमौक्तिकं करतले वेणुः करे कङ्कणं सर्वाङ्गे हरिचन्दनं सुललितं कण्ठे च मुक्तावलिः गोपश्रीपरिवेष्टितो विजयते गोपालचूडामणिः फुल्लेन्दीवरकान्तिमिन्दुवदनं वरहावतंसप्रियं श्रीवत्साङ्कमुदारकौस्तुभधरं पीताम्बरं सुन्दरं गोपीनां नयनोत्पलार्चिततनुं गोगोपसङ्घाभृतं गोविन्दं कणवेणुनादनपरं दिव्याङ्गभूषां भजे शशङ्खचक्रं सकरीटकुण्डलं सपेतवस्त्रं सरसेरुहेक्षणं सहारवक्षस्थलकौस्तुभं श्रियं नमामि विष्णुं शिरसा चतुर्भुजं त्वमेव माता च पिता त्वमेव बन्धुश्च सखा त्वमेव विद्या द्रविणं त्वमेव सर्वं मम देवदेव राम रामेति रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने। श्री गोपाल स्तोत्रम् येन मीन स्वरूपेण वेदा संरक्षिता पुरा सैव वेद संहर्ता गोपालः शरणं मम पृष्ठे यः कूर्मरूपेण दधार धरणीतलं सैव सृष्टिसंहर्ता गोपालः शरणं मम वाराहरूपा सम्भूत्या दंष्ट्राग्रेयो महिं दधौ सभूमिभारहरणो गोपालः शरणं मम जग्राहयो नृसिंहस्य रूपं प्रह्लादहेतवे स योद्धुमुद्यतः सम्यक् गोपालः शरणं मम येन वामनरूपेण वञ्चितो बलिभूमिपः स एव गोपनारीभिर्गोपालः शरणं मम येनेयं जामदग्नेयेन पृथिवी निःसत्रिया कृता स एव सत्रियहितो गोपालः शरणं मम दशास्यो दाशरथिना येन रामेण मारितः स पञ्चाश प्राप्तबलो गोपालः शरणं मम कालन्दीकर्षिता येन रामरूपेण कौतुकात् तज्जलक्रीडनासक्तो गोपालः शरणं मम येन बौद्धस्वरूपेण लोकापाखण्डमार्गगाः स एव पाखण्डहरो गोपालः शरणं मम गमिष्यन्ति संयम्येन राक्षसाः कल्किरूपिणा संरक्षतां गतिर्दाता गोपालः शरणं मम गोवर्धनो गिरिर्येन स्थापितः कञ्जवत्करे उलूखक्लेन सहितो गोपालः शरणं मम एकादश स्वीयधाम्ना मावलिं यो लिखेत् हृदि कृष्णप्रसादयुक्तस्य स याति परमां गतिम्। श्रीगोस्तोत्रम् अवतारो गवां श्रेष्ठः सर्वेषु भुवि जन्तुषु यतस्तासां विकारोऽपि
ह्युपकाराय जायते गच्छन्त्यः संस्थिता सुप्ता सकृन्मूत्रकृतोऽपि वा गावः पुनन्ति लोकास्त्रे न तो देवत्वमागता शुभ्रा पीतास्तथा श्यामाश्चित्रा विलोहितास्तथा कुर्वतीन्द्रहृदि स्थानं गावः प्रकृतिशोभना लोके मृतं यथा क्षीरं गोमयं पावनं परम् आयुर्धृतं तथा चैव मूत्रं रोगविनाशनम् अपूर्वं पञ्चगव्यं च तीर्थं कल्मषनाशनम् एषा परम्परा भव्या दुर्लभा सुरभिं विना प्रत्यक्ष देवता गावो वै लोकमातरः तस्मादर्चतमायेता रक्षणीया प्रयत्नतः गोदानं च परं दानं गोधनं च परं धनं गोभक्तिः परमा सिद्धिर्गोसेवा परमा गतिः गावो यत्र हि पूज्यन्ते पालयन्ते चैव यत्नतः गोपालो भगवास्तत्र मुदा वसति नित्यशः गावो मे पुरतः सन्तु गावो मे सन्तु पृष्ठतः गावो मे सर्वतः सन्तु गवां मध्ये वसाम्यहम् गां विना न हि मे शान्तिर्भवेद्यः परत्र च इति संचिन्त्य भगवान् गोलोकमधितिष्ठति अस्ति गोसदृशं नैव त्रिषु लोकेषु किञ्चन यद्वसे भगवान् विष्णुः पश्चाद्धावति नित्यशः गोमातस्त्वं हि धन्यासि धन्यं च तव जीवनं धन्याश्च ते नरालोके त्वत्सेवाव्रतिनस्य ये श्रीलक्ष्मीनारायण स्तोत्रम् आर्तानां दुःखशमने दीक्षितां प्रभुमव्ययम् अशेष जगदाधारं लक्ष्मीनारायणं भजे अपार करुणाम्बोधिम् आपद्बान्धवमच्युतम् अशेष दुःखशान्त्यर्थं लक्ष्मीनारायणं भजे भक्तानां वत्सलं भक्ति गम्यं सर्वगुणाकरम् अशेष दुःखशान्त्यर्थं लक्ष्मीनारायणं भजे सुहृदं सर्वभूतानां सर्वलक्षणसंयुतम् अशेष दुःखशान्त्यर्थं लक्ष्मीनारायणं भजे चिदचित् सर्वजन्तूनां आधारं वरदं परम् अशेष दुःखशान्त्यर्थं लक्ष्मीनारायणं भजे शङ्खचक्रधरं देवं लोकनाथं दयानिधिम् अशेष दुःखशान्त्यर्थं लक्ष्मीनारायणं भजे पीताम्बरधरं विष्णुं विलसत्सूत्रशोभितम् अशेष दुःखशान्त्यर्थं लक्ष्मीनारायणं भजे हस्तेन दक्षिणेन यजम् अभयप्रदमक्षरम् अशेष दुःखशान्त्यर्थं लक्ष्मीनारायणं भजे यः पठेत् प्रातरुत्थाय लक्ष्मीनारायणाष्टकं विमुक्तः सर्वपापेभ्यः विष्णुलोकं स गच्छति।